अथ पाराहि अनुग्रहाष्टकम् ईश्वर उवाच मातर्जगद्रचननाटकसूत्रधारास्त्वद्रूपमाकलयितुम् परमार्थतोऽयम् ईशोऽप्यमीश्वरपदम् समुपैति तादृक् कोऽन्यःस्तवम् किमिव तावकमादधातु नामानि किन्तु गृणतस्तव लोकतुण्डे नाडम्बरम् स्पृशति दण्डधरस्य दण्डः यल्लेशलम्बित भवाम्बुनिधिर्यतो यत् त्वन्नाम संश्रितिरियम् ननु नः स्तुतिस्ते समुदितः स्फुटरो महर्षः मातर्नमामि सुदिनानि सदेत्यमुंत्वा त्वा मभ्यर्थयेऽर्थमिति पूरयता दयालो इन्देन्दुमौलिविधिकेशवमौलिरत्न रोचिश्च योज्ज्वलितपादसरोजयुग्मे चेतो मतौ मम सदा प्रतिबिम्बिता त्वम् भूयाभवानि विदधातु सदोरुहारे लीलोद्धृतक्षितितलस्य वराह मूर्तेर्वाहमूर्तिरखिलार्थकरी त्वमेव प्रालेयरश्मिसुकलोल्लसितावतं सा त्वम् देवि बामतनुभागहरा रहस्य त्वामम्बत कनकोज्ज्वलकान्तिमन्तर्ये चिन्तयन्ति युवतीतनुमागलान्तम् चक्रायुधत्रिनयनाम्बरपोत्रिवक्त्राम् तेषाम् पदाम्बुजयुगम् प्रणमन्ति देवाः त्वत्सेवनस्खलितपापचयस्य यस्य मातर्मोक्षोऽपि यत्र न सताम् गणनामुपैति देवासुरोरगनृपालनमस्य पादस्तत्र श्रियः पटुगिरः कियदेवमस्तु किम् दुष्करम् त्वयि मनो गतायाम् किम् दुर्लभम् त्वयि विधानवदर्चितायाम् किम् दुष्करम् त्वयि सकृत्स्मृतिमागतायाम् किम् दुर्जयम् त्वयि कृतस्तुतिबादपुंसा इति श्रीबाराही अनुग्रहाष्टकम् सम्पूर्णम्